ॐ हं हनुमते नमः। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। श्री हनुमान अष्टोत्तरशतनाम स्तोत्रम्। आञ्जनेयो महावीरो हनुमान मारुतात्मजः तत्त्वज्ञान प्रदासीता देवी मुद्रा प्रदायकः अशोकवनिकाच्छेत्ता सर्वमाया विभञ्जनः सर्वबन्ध विमुक्ता च रक्षो विध्वंसकारकः परविद्या परिहारः परशौर्य विनाशनः परमंत्र निराकर्ता परयंत्र प्रभेदकः सर्वग्रह विनाशी च भीमसेन सहायकृत सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्थः सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभुः बलसिद्धिकरः सर्वा विद्यासम्पत्प्रदायकः कपिसेनानायकश्च भविष्यच्चतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्वालसन्नद्ध लम्बमानसिखोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः कारागृहविमुक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसुतः सीताशोकनिवारकः अञ्जनागर्भसम्भूतो वालार्कसदृशाननः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षयहन्ता काञ्चनाभः पञ्चवक्त्रो महातपाः लङ्किणी भञ्जना श्रीमान् सिंहिका प्राणभञ्जना गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो धीरः शूरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वार्तिमैनाकपूजितः कवलीकृतमार्ताण्ड मण्डलो विजितेन्द्रिया रामसुग्रीवसन्धाता महिरावणमर्दनः स्फटिकाभो वागधीशो नव्याकृतिपण्डितः चतुर्बाहुर्दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवननगाहर्ता शुचिर्वाग्मीदृढव्रतः कालनेमी प्रमथनो हरिमर्कटमर्कटः दान्ता शान्ता प्रसन्नात्मा शतकण्ठमदापहृत् योगी रामकथालोलः सीतान्वेषणपण्डितः वज्रदंष्टो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहितामोघः ब्रह्मास्त्रविनिवारकः पार्थध्वजाग्रौ संवासी सर्पञ्जरभेदकः दशबाहुर्लोकपूज्यो जाम्बवतीतिवर्धनः सीता समेत श्रीराम पादसेवा धुरन्धरा इत्येवं श्रीहनुमतो नाम्नामष्टोत्तरं शतं य पठेत् शृणुयात् नित्यं सर्वान् कामान् वाप्नुयात्। आञ्जनेयो महावीरो हनुमान मारुतात्मजः तत्त्वज्ञानप्रदासीता देवी मुद्रा प्रदायकः अशोकवनिकाच्छेत्ता सर्वमाया विभञ्जनः सर्वबन्धविमुक्ता च रक्षो विध्वंसकारकः
परविद्यापरिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेन सहायकृत् सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्थः सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभुः बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः कपिसेनानायकश्च भविष्यच्चतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्वालसन्नद्धः लम्बमानसिकोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः कारागृहविमुक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसुतः सीताशोकनिवारकः अञ्जनागर्भसम्भूतो वालार्कसदृशाननः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षयहन्ता काञ्चनाभः पञ्चवक्त्रो महातपाः लङ्किणीभञ्जना श्रीमान् सिंहिका प्राणभञ्जना गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो धीरः शूरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वार्धिमैनाकपूजितः कवलीकृतमार्ताण्ड मण्डलो विजितेन्द्रिया रामसुग्रीवसन्धाता महिरावणमर्दनः स्फटिकाभो वागधीशो नव्याकृतिपण्डितः चतुर्बाहुर्दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवननगाहर्ता शुचिर्वाग्मीदृणव्रतः कालनेमी प्रमथनो हरिमर्कटमर्कटः दान्ता शान्ता प्रसन्नात्मा शतकण्ठमदापहृत् योगी रामकथालोलः सीतान्वेषणपण्डितः वज्रदंष्टो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहितामोघा ब्रह्मास्त्रविनिवारकः पार्थध्वजाग्रसंवासी सरपञ्जरभेदकः दशबाहुर्लोकपूज्यो जाम्बवत्प्रीतिवर्धनः सीतासमेत श्रीराम पादसेवा धुरन्धरा इत्येवं श्रीहनुमतो नाम्नामष्टोत्तरं शतं य पठेत् शृणुयान्नित्यं सर्वान् कामान् वाप्नुयात् आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदा सीता देवी मुद्रा प्रदायकः अशोकवनिकाच्छेत्ता सर्वमाया विभञ्जनः सर्वबन्धविमुक्ता च रक्षो विध्वंसकारकः परविद्यापरिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेन सहायकृत् सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्थः सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभुः बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः कपिसेनानायकश्च भविष्यच्चतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान्
संचलद्वाल सन्नद्ध लम्बमानसिखोज्ज्वलः गन्धर्व विद्या तत्त्वज्ञो महाबल पराक्रमः कारागृह विमुक्ता च श्रृंखला बन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरी सुतः सीताशोक निवारकः अंजना गर्भ संभूतो वालार्क सदृशाननः विभीषण प्रियकरो दशग्रीव कुलान्तकः लक्ष्मण प्राणदाता च वज्रकायो महाद्युतिः चिरंजीवी राम भक्तो दैत्यकार्य विघातकः अक्षयहंता कांचनाभः पंचवक्त्रो महातपाः लंकिणी भंजना श्रीमान सिंहिका प्राण भंजना गंधमादन शैलस्थो लंकापुर विदाहकः सुग्रीव सचिवो धीरः सूरो दैत्य कुलान्तकः सुरार्चितो महातेजा रामचूड़ामणिप्रदः कामरूपी पिंगलाक्षो वार्धिमैनाक पूजितः कवलीकृत मार्तांड मंडलो विजितेन्द्रिया राम सुग्रीव संधाता महिरावण मर्दनः स्फटिकाभो वागधीशो नव्याकृति पंडितः चतुर्बाहुर्दीनबन्धुर् महात्मा भक्तवत्सलः संजीवन नगाहर्ता शुचिर्वाग्मीदृणव्रतः कालनेमी प्रमथनो हरिमर्कटमर्कटः दान्ता शान्ता प्रसन्नात्मा शतकण्ठमदापहृत योगी रामकथालोलः सीतान्वेषण पंडितः वज्रदंष्टो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित् प्रहितामोघा ब्रह्मास्त्र विनिवारकः पार्थध्वजाग्रौ संवासी सरपंजर भेदकः दशबाहुर्लोकपूज्यो जाम्बवतीति वर्धनः सीता समेत श्रीराम पादसेवा धुरंधरा इत्येवं श्री हनुमतो नामाष्टोत्तरं शतं य पठेत् शृणुयात् नित्यं सर्वान् कामान् वाप्नुयात् आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदा सीता देवी मुद्रा प्रदायकः अशोकवनिकाच्छेत्ता सर्वमाया विभञ्जनः सर्वबन्धविमुक्ता च रक्षो विध्वंसकारकः परविद्या परिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता परयंत्र प्रभेदकः सर्वग्रहविनाशी च भीमसेन सहायकृत सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्था सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभुः बलसिद्धिकरः सर्वा विद्यासम्पत्प्रदायकः कपिसेनानायकश्च भविष्यच्चतुराननः कुमार ब्रह्मचारी च रत्नकुण्डलदीप्तिमान् संचलद्वाल सन्नद्ध लम्बमानसिखोज्ज्वलः गन्धर्व विद्या तत्त्वज्ञो महाबल पराक्रमः कारागृह विमुक्ता च श्रृंखला बन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरी सुतः सीताशोक निवारकः अंजना गर्भ संभूतो वालार्क सदृशाननः विभीषण प्रियकरो दशग्रीव कुलान्तकः लक्ष्मण प्राणदाता च वज्रकायो महाद्युतिः चिरंजीवी राम भक्तो दैत्यकार्य विघातकः अक्षयहंता कांचनाभः पंचवक्त्रो महातपाः लंकिणी भंजना श्रीमान
सिंहिका प्राणभञ्जना गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो धीरः शूरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वार्धिमैनाकपूजितः कवलीकृतमार्ताण्ड मण्डलो विजितेन्द्रिया रामसुग्रीवसन्धाता महिरावणमर्दनः स्फटिकाभो वागधीशो नव्याकृतिपण्डितः चतुर्बाहुर्दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवननगाहर्ता शुचिर्वाग्मीदृढव्रतः कालनेमी प्रमथनो हरिमर्कटमर्कटः दान्ता शान्ता प्रसन्नात्मा शतकण्ठमदापहृत् योगी रामकथालोलः सीतान्वेषणपण्डितः वज्रदंष्टो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहितामोघा ब्रह्मास्त्रविनिवारकः पार्थध्वजाग्रसंवासी सर्पञ्जरभेदकः दशबाहुर्लोकपूज्यो जाम्बवतीतिवर्धनः सीता समेत श्रीराम पादसेवा धुरन्धरा इत्येवं श्रीहनुमतो नाम्नामष्टोत्तरं शतं य पठेत् शृणुयान्नित्यं सर्वान् कामान् वाप्नुयात् आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदा सीता देवी मुद्रा प्रदायकः अशोकवनिकाच्छेत्ता सर्वमाया विभञ्जनः सर्वबन्धविमुक्ता च रक्षो विध्वंसकारकः परविद्यापरिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेन सहायकृत् सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्था सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभुः बलसिद्धिकरः सर्वा विद्यासम्पत्प्रदायकः कपिसेनानायकश्च भविष्यच्चतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्वालसन्नद्ध लम्बमानशिखोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः कारागृहविमुक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसुतः सीताशोकनिवारकः अञ्जनागर्भसम्भूतो वालार्कसदृशाननः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षयहन्ता काञ्चनाभः पञ्चवक्त्रो महातपाः लङ्किणीभञ्जना श्रीमान् सिंहिका प्राणभञ्जना गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो धीरः शूरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वार्धिमैनाकपूजितः कवलीकृतमार्ताण्ड मण्डलो विजितेन्द्रिया रामसुग्रीवसन्धाता महिरावणमर्दनः स्फटिकाभो वागधीशो नव्याकृतिपण्डितः चतुर्बाहुर्दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवननगाहर्ता शुचिर्वाग्मीदृढव्रतः कालनेमी प्रमथनो
हरिमर्कटमर्कटः दान्ता शान्ता प्रसन्नात्मा शतकण्ठमदापहृत् योगी रामकथालोलः सीतान्वेषणपण्डितः वज्रदंष्ट्रो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहितामोघा ब्रह्मास्त्रविनिवारकः पार्थध्वजाग्रौ संवासी सर्पञ्जरभेदकः दशबाहुर्लोकपूज्यो जाम्बवत्प्रीतिवर्धनः सीता समेत श्रीराम पादसेवा धुरन्धरा इत्येवं श्रीहनुमतो नाम्नामष्टोत्तरं शतं य पठेत् शृणुयान्नित्यं सर्वान् कामान् वाप्नुयात् आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदा सीता देवी मुद्रा प्रदायकः अशोकवनिकाच्छेत्ता सर्वमाया विभञ्जनः सर्वबन्धविमुक्ता च रक्षो विध्वंसकारकः परविद्यापरिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेन सहायकृत् सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्था सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभुः बलसिद्धिकरः सर्वा विद्यासम्पत्प्रदायकः कपिसेनानायकश्च भविष्यच्चतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्वालसन्नद्ध लम्बमानसिखोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः कारागृहविमुक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसुतः सीताशोकनिवारकः अञ्जनागर्भसम्भूतो वालार्कसदृशाननः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षहन्ता काञ्चनाभः पञ्चवक्त्रो महातपाः लङ्किणीभञ्जनः श्रीमान् सिंहिका प्राणभञ्जनः गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो धीरः शूरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वार्तिमैनाकपूजितः कवलीकृतमार्ताण्ड मण्डलो विजितेन्द्रिया रामसुग्रीवसन्धाता महिरावणमर्दनः स्फटिकाभो वागधीशो नव्याकृतिपण्डितः चतुर्बाहुर्दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवननगाहर्ता शुचिर्वाग्मीदृढव्रतः कालनेमी प्रमथनो हरिमर्कटमर्कटः दान्ता शान्ता प्रसन्नात्मा शतकण्ठमदापहृत् योगी रामकथालोलः सीतान्वेषणपण्डितः वज्रदंष्ट्रो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहितामोघा ब्रह्मास्त्रविनिवारकः पार्थध्वजाग्रौ संवासी सर्पञ्जरभेदकः दशबाहुर्लोकपूज्यो जाम्बवत्प्रीतिवर्धनः सीता समेत श्रीराम पादसेवा धुरन्धरा इत्येवं श्रीहनुमतो नाम्नामष्टोत्तरं शतं य पठेत् शृणुयान्नित्यं सर्वान् कामान् वाप्नुयात् आञ्जनेयो महावीरो
हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदासीता देवी मुद्रा प्रदायकः अशोकवनिकाच्छेत्ता सर्वमाया विभञ्जनः सर्वबन्धविमुक्ता च रक्षो विध्वंसकारकः परविद्यापरिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेन सहायकृत् सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्थः सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभुः बलसिद्धिकरः सर्वा विद्यासम्पत्प्रदायकः कपिसेनानायकश्च भविष्यच्चतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्वालसन्नद्ध लम्बमानसिखोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः कारागृहविमुक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसुतः सीताशोकनिवारकः अञ्जनागर्भसम्भूतो वालार्कसदृशाननः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षयहन्ता काञ्चनाभः पञ्चवक्त्रो महातपाः लङ्किणीभञ्जनः श्रीमान् सिंहिका प्राणभञ्जना गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो धीरः शूरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वार्तिमैनाकपूजितः कवलीकृतमार्ताण्ड मण्डलो विजितेन्द्रिया रामसुग्रीवसन्धाता महिरावणमर्दनः स्फटिकाभो वागधीशो नव्याकृतिपण्डितः चतुर्बाहुर्दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवननगाहर्ता शुचिर्वाग्मीदृढव्रतः कालनेमी प्रमथनो हरिमर्कटमर्कटः दान्ता शान्ता प्रसन्नात्मा शतकण्ठमदापहृत् योगी रामकथालोलः सीतान्वेषणपण्डितः वज्रदंष्टो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहितामोघा ब्रह्मास्त्रविनिवारकः पार्थध्वजाग्रसंवासी सर्पञ्जरभेदकः दशबाहुर्लोकपूज्यो जाम्बवतीतिवर्धनः सीतासमेत श्रीराम पादसेवा धुरन्धरा इत्येवं श्रीहनुमतो नाम्नामष्टोत्तरं शतं य पठेत् शृणुयान्नित्यं सर्वान् कामानवाप्नुयात् आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदासीता देवी मुद्रा प्रदायकः अशोकवनिकाच्छेत्ता सर्वमाया विभञ्जनः सर्वबन्धविमुक्ता च रक्षो विध्वंसकारकः परविद्यापरिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेन सहायकृत् सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्थः सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः
सर्वरोगहरः प्रभुः बलसिद्धिकरः सर्वा विद्यासम्पत्प्रदायकः कपिसेनानायकश्च भविष्यच्चतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्वालसन्नद्ध लम्बमानसिखोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः कारागृहविमुक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसुतः सीताशोकनिवारकः अञ्जनागर्भसम्भूतो वालार्कसदृशाननः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षयहन्ता काञ्चनाभः पञ्चवक्त्रो महातपाः लङ्किणीभञ्जनः श्रीमान् सिंहिका प्राणभञ्जनः गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो धीरः शूरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वार्धिमैनाकपूजितः कवलीकृतमार्ताण्ड मण्डलो विजितेन्द्रिया रामसुग्रीवसन्धाता महिरावणमर्दनः स्फटिकाभो वागधीशो नव्याकृतिपण्डितः चतुर्बाहुर्दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवननगाहर्ता शुचिर्वाग्मीदृढव्रतः कालनेमी प्रमथनो हरिमर्कटमर्कटः दान्ता शान्ता प्रसन्नात्मा शतकण्ठमदापहृत योगी रामकथालोलः सीतान्वेषणपण्डितः वज्रदंष्टो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहितामोघः ब्रह्मास्त्रविनिवारकः पार्थध्वजाग्रौ संवासी सर्पञ्जरभेदकः दशबाहुर्लोकपूज्यो जाम्बवतीतिवर्धनः सीता समेत श्रीराम पादसेवा धुरन्धरा इत्येवं श्रीहनुमतो नाम्नामष्टोत्तरं शतं य पठेत् शृणुयात् नित्यं सर्वान् कामान् वाप्नुयात् आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदा सीता देवी मुद्राप्रदायकः अशोकवनिकाच्छेत्ता सर्वमायाविभञ्जनः सर्वबन्धविमुक्ता च रक्षो विध्वंसकारकः परविद्यापरिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेनसहायकृत् सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्थः सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभुः बलसिद्धिकरः सर्वा विद्यासम्पत्प्रदायकः कपिसेनानायकश्च भविष्यच्चतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्वालसन्नद्ध लम्बमानसिखोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः कारागृहविमुक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसुतः सीताशोकनिवारकः अञ्जनागर्भसम्भूतो वालार्कसदृशाननः विभीषणप्रियकरो दशग्रीवकुलान्तकः
लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षयहन्ता काञ्चनाभः पञ्चवक्त्रो महातपाः लङ्किणी भञ्जना श्रीमान् सिंहिका प्राणभञ्जना गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो धीरः शूरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वार्धिमैनाकपूजितः कबलीकृतमार्ताण्ड मण्डलो विजितेन्द्रिया रामसुग्रीवसन्धाता महिरावणमर्दनः स्फटिकाभो वागधीशो नव्याकृतिपण्डितः चतुर्बाहुर्दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवननगाहर्ता शुचिर्वाग्मीदृढव्रतः कालनेमी प्रमथनो हरिमर्कटमर्कटः दान्ता शान्ता प्रसन्नात्मा शतकण्ठमदापहृत् योगी रामकथालोलः सीतान्वेषणपण्डितः वज्रदंष्टो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहितामोघा ब्रह्मास्त्रविनिवारकः पार्थध्वजाग्रौ संवासी सर्पञ्जरभेदकः दशबाहुर्लोकपूज्यो जाम्बवतीतिवर्धनः सीता समेत श्रीराम पादसेवा धुरन्धरा इत्येवं श्रीहनुमतो नाम्नामष्टोत्तरं शतं य पठेत् शृणुयात् नित्यं सर्वान् कामान् वाप्नुयात् आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदा सीता देवी मुद्रा प्रदायकः अशोकवनिकाच्छेत्ता सर्वमाया विभञ्जनः सर्वबन्धविमुक्ता च रक्षो विध्वंसकारकः परविद्यापरिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेन सहायकृत् सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्था सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभुः बलसिद्धिकरः सर्वा विद्यासम्पत्प्रदायकः कपिसेनानायकश्च भविष्यच्चतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्वालसन्नद्ध लम्बमानशिखोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः कारागृहविमुक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसुतः सीताशोकनिवारकः अञ्जनागर्भसम्भूतो वालार्कसदृशाननः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षयहन्ता काञ्चनाभः पञ्चवक्त्रो महातपाः लङ्किणी भञ्जना श्रीमान् सिंहिका प्राणभञ्जना गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो धीरः शूरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वार्धिमैनाकपूजितः कबलीकृतमार्ताण्ड मण्डलो विजितेन्द्रिया रामसुग्रीवसन्धाता महिरावणमर्दनः स्फटिकाभो वागधीशो
नव्याकृतिपण्डितः चतुर्बाहुर्दीनबन्धुः महात्मा भक्तवत्सलः सञ्जीवन नगाहर्ता शुचिर्वाग्मीदृढव्रतः कालनेमी प्रमथनो हरिमर्कटमर्कटः दान्ता शान्ता प्रसन्नात्मा शतकण्ठमदापहृत् योगी रामकथालोलः सीतान्वेषणपण्डितः वज्रदंष्टो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहितामोघा ब्रह्मास्त्रविनिवारकः पार्थध्वजाग्रौ संवासी सर्पञ्जरभेदकः दशबाहुर्लोकपूज्यो जाम्बवत्प्रीतिवर्धनः सीता समेत श्रीराम पादसेवा धुरन्धरा इत्येवं श्रीहनुमतो नाम्नामष्टोत्तरं शतं य पठेत् शृणुयान्नित्यं सर्वान् कामान् वाप्नुयात् आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदा सीता देवी मुद्रा प्रदायकः अशोकवनिकाच्छेत्ता सर्वमाया विभञ्जनः सर्वबन्धविमुक्ता च रक्षो विध्वंसकारकः परविद्यापरिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेन सहायकृत् सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्थः सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभुः बलसिद्धिकरः सर्वा विद्यासम्पत्प्रदायकः कपिसेनानायकश्च भविष्यच्चतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्वालसन्नद्ध लम्बमानसिखोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः कारागृहविमुक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसुतः सीताशोकनिवारकः अञ्जनागर्भसम्भूतो वालार्कसदृशाननः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षयहन्ता काञ्चनाभः पञ्चवक्त्रो महातपाः लङ्किणीभञ्जनः श्रीमान् सिंहिका प्राणभञ्जनः गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो धीरः शूरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वार्धिमैनाकपूजितः कवलीकृतमार्ताण्ड मण्डलो विजितेन्द्रिया रामसुग्रीवसन्धाता महिरावणमर्दनः स्फटिकाभो वागधीशो नव्याकृतिपण्डितः चतुर्बाहुर्दीनबन्धुः महात्मा भक्तवत्सलः सञ्जीवन नगाहर्ता शुचिर्वाग्मीदृढव्रतः कालनेमी प्रमथनो हरिमर्कटमर्कटः दान्ता शान्ता प्रसन्नात्मा शतकण्ठमदापहृत् योगी रामकथालोलः सीतान्वेषणपण्डितः वज्रदंष्टो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहितामोघा ब्रह्मास्त्रविनिवारकः पार्थध्वजाग्रौ संवासी सर्पञ्जरभेदकः दशबाहुर्लोकपूज्यो जाम्बवत्प्रीतिवर्धनः सीता समेत श्रीराम
पादसेवा धुरन्धरा। इत्येवं श्रीहनुमतो नाम्नामष्टोत्तरं शतं। य पठेत् शृणुयात् नित्यं सर्वान् कामान् वाप्नुयात्।